श्रीमती रामानुजाय नमः। श्रीमद्भागवतम् Canto 1 Chapter 3 सूत उवाच जगृहे पौरुषं रूपं भगवान् महत् आतिपिः सम्बोधं षोडशकलम् आदौ लोकसिसृषया यस्यां पसित्सयानस्य योगनिद्रां विधन्वतः नाभिह्रताम्बुजात् आसीत् ब्रह्म विश्वसृजां पतिः यस्यावयव संस्थानैकल्पितो लोकविस्तरः तद्वै भगवतो रूपं विचुत्तं सत्त्वम् ऊर्जितम् पश्यन्ति अतो रूपम् अत प्रचक्षुषा सहस्रपादोरुभुजाननाद्भुतं सहस्रमूर्धस्रवनाशी नाशिकं सहस्रमौलि अम्बर कुण्डलोल्लसत् एतन्नानावताराणां निदानं बीजमव्ययं यस्यां चांसेन सृज्यन्ते देवतिर्यन्नरादयः स एव प्रथमं देवः कौमारं सर्गम् आश्रितः सचार दुश्चरं ब्रह्मचर्यम् अखण्डितम् द्वितीयं तु भवायास्य रसातलकथां महीम् उत्तरिष्यन् उपादत्त यज्ञे स शौकरं बभुः तृतीयं ऋषिसर्गं वै देवर्षित्वम् उभेत्य सः तन्त्रं सात्वतम् आचष्ट नैष्कर्म्यं कर्मणां यतः दुर्ये धर्मकलासर्गे नरनारायणवृषि भूत्वात्मोपशमोपेतम् अकरोत् दुश्चरं तपः पञ्चमः कपिलो नाम चित्ते सकालविप्लुतं प्रोवाच सुरये साङ्ख्यं तत्त्वक्रामविनिर्णयम् षष्ठम् अध्रेरबध्यद्भं भृतप्राप्तो न सूयया आन्वीक्षिकीम् अलर्काय प्रह्लादादिप्यौषिभान् ततः सप्तम आकूत्यां रुचेर्यज्ञोऽप्यजायत स यामास्त्यै सुरगणैरभात् स्वायम्भुवान्तरम् अष्टमे मेरुदेव्यां नाभेर्जादवुरुक्रम दर्शयन् वर्त्मतीराणां सर्वाश्रमनमस्कृतम् ऋषिभिर्याचितोपेजे नवमं पार्थिवं बभुः दुक्ते मामौषधीर्विप्रास्तेनायं च उचत्तमः रूपं स जगृहे मात्स्यं चाक्षुषो तटी सम्प्लवे नाभि महिमय्याम् अभात् वैवस्वतं मनुम् सुरासुराणाम् उन्नतिं मथ्नतां मन्त्राचलं तत्रैकमठरूपेण पृष्ठ एकादशे विभुः तान्वन्तरं द्वादशमं त्रयोदशमं एव च अभाययत्सुरानन्यान् मोहिन्या मोहयन् स्त्रिया चतुर्दशं नारसिंहं पेप्रदैत्येन्तरं मूर्जितं ततार करजैरूराव ईरकं कटकृति यथा पञ्चदशं वामनकं कृत्वा
वरं फलेः पतत्रयं यास्यमानः प्रत्यादित्सुस्त्रीपुष्टभम् अवतारे षोडचमे पश्यन् ब्रह्मद्रुहो नृपान् त्रिसप्तकृत्वः कुपितो निशत्रामकरोन्महीम् ततः सप्तदशे जातसत्यवत्यां पराचरात् चक्रे वेदतरोऽसागात् दृष्ट्वा पुंसोऽल्पमेतसः नरदेवत्वमापन्न सुरकार्यचिकीर्षया समुद्रनिग्रहादीनि चक्रे वीर्याणि अतः परम् एकोनविंशे विंशतिमे वृष्णिषु प्राप्य जन्मनि रामकृष्णाविति भुवो भगवान् अकरत् परम् ततः कलौ सम्प्रवृत्ते सम्मोहायासुरद्विषां बुद्धो नाम्नाञ्जनसुतः कीकटेषु भविष्यति अथासो युगसन्ध्यायां दस्युप्रायेषु राजसु जनिता विष्णुयशसो नाम्ना कल्किर्जगत्पतिः अवतारा हि असङ्ख्येया हरेः सत्त्वनिधेर्द्विजा यथा वितासि नग्गुल्या सरसस्युः ऋषयो मनवो देवा मनुपुत्रा महौजसः कला सर्वे हरेर्येव सप्रजापतयः स्मृता ये तेषां च कला पुंस कृष्णस्तु भगवान् स्वयम् इन्द्रारिव्याकुलं लोकं मृदयन्ति युगे युगे जन्मगुह्यं भगवतो य एतत् प्रयतो नरः चायं प्रातर्गृह्णन् भक्त्या दुःखग्रामात् विमुच्यते एतद्रूपं भगवतो हि अरूपस्य आत्मनः मायागुणैर्विरचितं महतादिभिरात्मनि यथा नभसि मेघौको रेणुर्वा पार्थिवो नीले एवं द्रष्टरिदृत्यस्त्वम् आरोपितम् अबुद्धिभिः अतः परं यत् अव्यक्तम् अव्यूढगुणबृंहितम् अदृष्टाश्रुतवस्तुत्वात् स जीवो यत्पुनर्भवः यत्रेमे सत्तसद्रूपे प्रदिशिते स्वसंविदा अविद्ययात्मनि कृते इति तत् ब्रह्मदर्शनम् यति येषो भरता देवी माया पैसारथिमति सम्पन्न एवेति विदुर्महिम्नि स्वे महीयते एवं जन्मानि कर्माणि हि अकर्तुरजनस्य च वर्णयन्ति स्म कवयो वेद गुह्यानि हृत्पतेः तवायिदं विश्वम् अमोघलीलः सृजति अवदि अद्दि न सज्जतेऽस्मिन् भूतेषु चान्तर्हित आत्मतन्त्रः षड्वर्गिकं जिघ्रति षड्गुणेशः न चास्य कश्चिन्निपुणेन धातुरवैति जन्तुकुमनीषवूतिः नामानि रूपाणि मनोवचोभिः सन्तन्वतो नटच्छर्य इवाज्ञः तवेतु धातु पदवीं परस्य दुरन्तवीर्यस्य रताङ्गपाणे यो मायया सन्ततयानुवृत्त्या
भजेत तत्पादसरोजगन्धम् अदेहधन्या भगवन्त इत्थं यद्वासुदेवे येललोकनाथे कुर्वन्ति सर्वात्मकम् आत्मभावं न यत्र भूय परिवर्त उग्र इदं भागवतं नाम पुराणं ब्रह्म संहितम् उत्तमश्लोकचरितं चकार भगवान् ऋषिः निःश्रेयसाय लोकस्य तन्यं स्वस्ति अयनं महत् तत्थितं ग्राहयाम् आस सुतम् आत्मवताम्बरं सर्ववेदेतिहासानां सारं समुद्धृतम् संश्रावयाम् आश महाराजं परीक्षितं प्रायोपविष्टं गङ्गायां परीतं परमर्षिभिः कृष्णे स्वतामोपगते धर्मज्ञानादिभिः सह कलौ नष्टतृचां येष पुरार्नको दुनोतितः तत्र कीर्तयतो विप्रर्षेर्भूरितेजसः अहं सात्यगमं तत्र निविष्टस्तत् अनुग्रहात् सोऽहं वः श्रावयिष्यामि यथातीतं यथामतिः श्रीकृष्णाय नमः।